જય શ્રી સ્વામિનારાયણ। આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ। આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ। તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાયેલ શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપીએ। હરિ ઓમ સહસ્ર શીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકૌ સર્વત્ય સ્પૃતપાત્ય તિષ્ઠત દશાંગુલમ પુરુષ એવેતકૌ સર્વં જદભૂतं જશ્ચ ભાવ્યમ ઉતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમાતો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃतं દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનાશને અભિ તતો વિરાડ જાયત વિરાજો અધિપુરુષઃ સજાતો અત્યરિષ્ટત પશ્ચાદ ભૂમિમતો પુરઃ તસ્માદ્ધગ્યાત સર્વહૂતઃ સંભૃતં પ્રિખદાજ્યમ પશુંસ્તાશ્ચક્રે વાયવ્યાનારણ્ય ગ્રામ્યાશ્ચ યે તસ્માદ્ધગ્યાત સર્વહૂતરીચઃ સમાની જગનીરે નિહતાઃ સાર્જુનેન રહેણેષુ યે પ્રવર્તયિષ્યન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાનૃતાં પ્રાપ્તા નૃષિંસ્તાત તથોદ્ધવં તતો વીતાસુરેભ્યોऽહં સદ્ધર્મં સ્થાપયન્ન જ સદ્ધર્મં સ્થાપયન્ન જ। બોલો સ્વામિનારાયણ ભગવાનની જય, શ્રી હરિ કૃષ્ણ મહારાજની જય, શ્રી રાધારમણ દેવની જય, શ્રી લક્ષ્મીનારાયણ દેવની જય, શ્રી નરનારાયણ દેવની જય, શ્રી ગોપીનાથજી મહારાજની જય, શ્રી મદન મોહનજી મહારાજની જય, શ્રી કષ્ટભંજન દેવની જય। અથ ચતુર્થ પ્રકરણે દ્વાત્રિંશોऽધ્યાયઃ સુવ્રત ઉવાચ સ્વામિનારાયણાય સ્વાહા અથ યે કૌસલાયાતઃ શંખોદ્ધારાત ગોમતીમ આગત્ય તે તુ તમ સાધું તત્તીરેભ્ય ગવેષયન સ્વામિનારાયણાય સ્વાહા તમ દૃષ્ટ્વા તુ તે તત્ર સચિંતા ગોમતી તટે સાશ્રુનેત્રામ્લાનવક્ત્રા નિઃશ્વસન્તો વ્યતર્કયન સ્વામિનારાયણાય સ્વાહા। અહો કિમેતત્ સંચાતં દેવયોગેન દુષ્કૃતં દયાલુઃ સ મહાન સાધુઃ
क्व गतोति प्रियो हरेः स्वामिनारायणाय स्वाहा कथं वयं गमिष्यामो विना तं दुर्गपत्तनं स्वमुखं दर्शयिष्यामः स्वामिनः पुरतः कथं स्वामिनारायणाय स्वाहा तत्र वा किं वदिष्यामो वयं देवहता ननु नृपोपालम्भवाचश्च श्रोष्यामो रुदन्तुदः कथं स्वामिनारायणाय स्वाहा तदाहमानसारामो मया तु कथितं पुरा त्यक्त्वा तं नैव गन्तव्यम् इति तत्कोऽपि नाशृणोत् स्वामिनारायणाय स्वाहा गोपालस्तमथोवाच ज्येष्ठभ्रातुर्वचो मया कथमुल्लङ्घनीयं स्याद् एष पित्रा समो यतः स्वामिनारायणाय स्वाहा नन्दरामस्तदोवाच समाधिर्दैर्घ्यमस्य तु आदावेव त्वया प्रोक्तं वृथा मां शपसे किमु स्वामिनारायणाय स्वाहा अथः मानसारामो भावि यत्तद्भवेत् ध्रुवं वृथा चिन्ता न कर्तव्या स्मर्तव्यो दुःखः हरिः स्वामिनारायणाय स्वाहा यद्दर्शनार्थमायाता वयं श्रीस्वाम्यनुज्ञया स एव द्वारिकाधीशः संविधास्यति नः किल स्वामिनारायणाय स्वाहा दयानिधिमुनिर्रसौ भक्तो भगवतो महान् हित्वा स्मान् सर्वथान्येव गच्छेद्दुर्गपुरं किल स्वामिनारायणाय स्वाहा शङ्खोद्धारं गतो नूनम् एष इत्येव भाति मे आगमिष्यत्यथात्रैव स्थेयमस्माभिरत्र तत्स्वामिनारायणाय स्वाहा इति तद्वचनं श्रुत्वा तौ तथेत्युच्चतुस्ततः स्मरन्तो द्वारिकाधीशं तत्रोषुस्ते हरिं नृप स्वामिनारायणाय स्वाहा गोमत्यां प्रातराप्लुत्य कृत्वा नित्यविधिं च ते तत्रत्यद्वारिकेशस्य चक्रुः प्रत्यहमीक्षणं स्वामिनारायणाय स्वाहा सचिन्तास्ते चतुर्थे निकृत्वेकादश्युपोषणं पाकं विधाय द्वादश्यां चक्रुस्तत्साधु चिन्तनं स्वामिनारायणाय स्वाहा अहो इद्रुकुतो भाग्यम् अस्माकं कुधियां भवेत् यदत्र स महायोगी कुर्यादागत्य पारणां स्वामिनारायणाय स्वाहा नन्दरामस्तावदाह दक्षः स्फुरन्ति मत्करः मानसाराम आहाथ दक्षं मेक्षि स्फुरत्यपि स्वामिनारायणाय स्वाहा गोपाल आह स्वप्नेद्य मया प्रातः स ईक्षितः आयाति द्वारिकाधीशं हृदि धृत्वेति निश्चितं स्वामिनारायणाय स्वाहा शुभानित्थं निमित्तानि वदन्तस्ते परस्परम् आयान्तं ददृशुर्दूरात् गजेन्द्रमिव तं मुनि स्वामिनारायणाय स्वाहा एह्येह्यहो अहो स्वामिन्नितिप्लुतगिरस्त्रयः अभ्यद्रवंस्ते विप्रास्तं प्राणः प्राणमिवादरात् स्वामिनारायणाय स्वाहा अथालिङ्ग्यं चिरं दोर्भ्यां हसन्तस्ते परस्परं स्वावासमेत्य चान्योन्यं प्रपच्छुः कुशलं ततः स्वामिनारायणाय स्वाहा स्नापयित्वा भोजयित्वा विप्रास्ते तं महामुनिं स्वयं भुक्त्वा स वृत्तान्तं कथयन्तो नयन्निदिनं स्वामिनारायणाय स्वाहा उषित्वा तां निशां तत्र प्रातस्ते निर्ययुस्ततः शुक्लषष्ठां तपस्यस्य लेभिरे दुर्गपत्तनं स्वामिनारायणाय स्वाहा यत्र यत्रोषिता मार्गे तत्र तत्र जते निशि स्वप्ने पश्यन् सहायान्तं सश्रियं द्वारिकेश्वरं स्वामिनारायणाय स्वाहा सम्प्राप्यते दुर्गपुरं सभायामास्थितं हरिं प्रणेमुर्दण्डवद्भक्त्या मानयामास सोपितान् स्वामिनारायणाय स्वाहा वृत्तान्तमखिलं स्वस्य विना श्रीकृष्णदर्शनं स मुनिः प्राह तत्रत्यं स्नानाङ्केक्षावरोधनं स्वामिनारायणाय स्वाहा तत्श्रुत्वा साधवः सर्वे खेदमापुर्भृशं हृदि स्वेषां हि द्वारिकायात्रा न स्यादित्याप्तनिश्चयाः स्वामिनारायणाय स्वाहा इति तान् खिन्नमनसो वीक्ष्योवाच पुनः स च स्वस्य कृष्णे क्षणं तस्माद् वरप्राप्तिं च तत्त्वतः स्वामिनारायणाय स्वाहा तदा कर्ण्याति संहष्टः साधवस्तं ववन्दिरे प्रशंसुश्च बहुधा लेभिरे निवृत्ति परां स्वामिनारायणाय स्वाहा स्वयं च मुनिराट् स्वामी तं प्रशंसन् पुनः पुनः अविवदत्तदेवासौ भक्तान् आनन्दयन् निजान् स्वामिनारायणाय स्वाहा तत्रञ्चं सोऽपि वृत्तान्तं कथयित्वाखिलं मुनिः प्राह सर्वे प्रसादोऽयं त्वत्कृपाया इति ध्रुवं स्वामिनारायणाय स्वाहा उत्सवं द्वारिकेशस्य दोलाख्यं मासि फाल्गुने सद्यः प्राप्तं कर्तुमेच्छत् ततो वृत्तालये हरिः स्वामिनारायणाय स्वाहा त्यागिभिर्गृहिभिः साकं योषाभिश्च स सद्गुरुः
वृत्तालयं गन्तुमिच्छन् सर्वानाज्ञापयत्ततः स्वामिनारायणाय स्वाहा लिखित्वा पत्रिका दूतान् प्रेषयित्वा च सर्वतः देशान्तरेभ्य स्वान् भक्तान् आह्वयामास सत्वरं स्वामिनारायणाय स्वाहा तस्यां निशायां सुप्तास्ते सन्तः सर्वेप्यचक्षत स्वप्ने वृत्तालयं यान्तं सश्रियं द्वारिकेश्वरं स्वामिनारायणाय स्वाहा प्रातरुत्थाय ते प्रोचुः स्वप्नवृत्तं हरेः पुरः स उवाच तदा स्वामी सत्यमेतन्न संशयः स्वामिनारायणाय स्वाहा सप्तम्यां सततः सर्वैः साकं भक्तैः सहस्रशः स्वामी श्रीसहजानन्दो निर्ययो दुर्गपत्तनात् स्वामिनारायणाय स्वाहा समारूढो वाहं जविनमरुणं मञ्जुलगतिं दधद्वल्गां वामे करकमलकोशेति मृदुले परे वेत्रं चासौ सितसकलवासाः परिवृतो हयारूढैः सोमा प्रमुख निज भक्तैः पथिययो स्वामिनारायणाय स्वाहा एकादशी दिने सायं प्राप वृत्तालयं स च नानाग्रामपुरेभ्यश्च तत्रेयुर्युथशो जनाः स्वामिनारायणाय स्वाहा मुक्तानन्दोऽपि तत्रागान् मुनिराड्वटपत्तनात् विजित्य वादिनः सर्वान् साकं पौरजनैर्नृप स्वामिनारायणाय स्वाहा द्वारिकाधीश्वरं कृष्णं लक्ष्मीनारायणाख्यया तं स्थितं वीक्षते सर्वे भक्तः प्रापुः परां मुदं स्वामिनारायणाय स्वाहा तत्रागता ये गृहीणास्तेऽपि त्यागी जना इव प्रायशो ददृशुः स्वप्ने द्वारिकाधीशमागतं स्वामिनारायणाय स्वाहा तत्तोति विस्मिता लोकाः सर्वे तं दृढनिश्चयः भूपूजुः परया भक्त्या स्वाधिकारानुसारतः स्वामिनारायणाय स्वाहा एवं स्वयं स भगवान् स्वस्यैवागमनादिकं लीलया दर्शयामास नातो ज्ञेया तयोर्भिदा स्वामिनारायणाय स्वाहा स्वामी च सकलैः शिष्यैस्ततो दोलामहोत्सवं कारयामास सम्भारेर्महद्भिर्द्वारिकेशितुः स्वामिनारायणाय स्वाहा सभक्षभोजेर्बहुभीष्टलेह्यैश्चोष्यैश्च साधून् सकलान् नरेश अतर्पयत् सम्परिवेशयन् स्वान् परिभ्रमन् पङ्क्तिषु भूरि कृत्वा स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रधर्मशास्त्रे चतुर्थप्रकरणे वृत्तालयमाहात्म्ये द्वारिकापुरात् श्रीकृष्णागमनोत्सवनिरूपणनाम 32 स्वामिनारायणाय स्वाहा अथ चतुर्थप्रकरणे 33 सुव्रत उवाच स्वामिनारायणाय स्वाहा यदा स भगवांस्तत्र समायातो दयानिधिः तदानीं तस्य सकलः परिवारोऽप्युपाययो स्वामिनारायणाय स्वाहा द्वारिकापररूपेण सरोरूपेण गोमती तस्थौ तत्र समागत्य तीर्थवृन्दम् इतस्ततः स्वामिनारायणाय स्वाहा ततो लीला नरवपुः श्रीहरिर्द्वारिकेश्वरः स तीर्थपरिवारोऽत्र समायात इति ब्रुवन् स्वामिनारायणाय स्वाहा द्वारिकायाम् इवात्रापि तप्तमुद्राभिरङ्कनं सर्वानचीकरद्भक्तांस्तत्फलं भूरि वर्णयन् स्वामिनारायणाय स्वाहा त्यागिनस्तेथं तं सर्वे दृष्ट्वा श्रीद्वारिकेश्वरं सम्पूज्य स यथायोग्यम् आसलब्धमनोरथः स्वामिनारायणाय स्वाहा स्नात्वा सरसि गोमत्यां जगृहुस्तप्तमुद्रिकाः सम्पूर्णां द्वारिकायात्रां मेनिरे कृपया हरेः स्वामिनारायणाय स्वाहा निशि तत्र सभा चासीन् महति कृष्णमन्दिरे उपाविशंस्तत्र भक्तः पुमांसश्च स्त्रियोऽखिलाः स्वामिनारायणाय स्वाहा स्थित उच्चासने तत्र हरिस्थानब्रवीद्वचः यूयं शृणुत सर्वेऽपि जनामद्वचनं हितं स्वामिनारायणाय स्वाहा अत्र श्रीद्वारिकाधीशः कृष्णः स्वयमुपागतः इति तु ज्ञातमेवाद्य सर्वैः प्रत्यक्षदर्शनात् स्वामिनारायणाय स्वाहा वसेद्यत्रेष तत्रैव परिवारोऽस्य सर्वशः वसेद् इत्येव जानीहि
आनीत नृपस्यानुचरा इव स्वामिनारायणाय स्वाहा तस्माद्दैतां पुरीं वित्त द्वारिकामेव त्वत्पुरीं तडागं गोमतीं वित्त तत्र तीर्थानि सर्वशः स्वामिनारायणाय स्वाहा स्नानं येत्र करिष्यन्ति ते मोक्ष्यन्त्यघसङ्गतः तर्पयिष्यन्ति ये पितॄन् तृप्तिस्तेषां च भूयसे स्वामिनारायणाय स्वाहा मुण्डनं चोपवासश्च श्राद्धं ब्राह्मणभोजनं ब्रह्मचर्यम् अहिंसा च सर्वतीर्थेष्वयं विधिः स्वामिनारायणाय स्वाहा पिण्डदानयुतं श्राद्धं कर्तव्यमिह पुरुषैः भविष्यत्यक्षया तृप्तिस्तत्पितॄणां तु तेन वै स्वामिनारायणाय स्वाहा चातुर्मास्ये कार्तिके वा मार्गे वा माघमासि ये स्नास्यन्ति नियमात् प्रातस्ते प्राप्स्यन्ति प्सितं फलं स्वामिनारायणाय स्वाहा कृष्णस्य मन्दिरे चात्र करिष्यन्ति जपं तु ये शीघ्रमेव हि तेषां च फलसिद्धिर्भविष्यति स्वामिनारायणाय स्वाहा श्रीमद्भागवतादीनां पूरश्चर्यां च ये द्विजः करिष्यन्त्यत्र ते भुक्तिं मुक्तिं चाप्स्यन्ति वाञ्छितां स्वामिनारायणाय स्वाहा यः पठिष्यत्युपोष्यात्र श्रीमद्भागवतं द्विजः पाठनैकेन सोपीष्टं फलं प्राप्स्यति निश्चितं स्वामिनारायणाय स्वाहा लक्ष्मीनारायणादीनां महापूजां नरोत्रये करिष्यन्ति त आप्स्यन्ति गोलोके परमं सुखं स्वामिनारायणाय स्वाहा लघुपूजां करिष्यन्ति ये च कृष्णस्य दुर्बलाः अक्षयं सुकृतं तेषां धाम चाप्स्यन्ति ते हरेः स्वामिनारायणाय स्वाहा साधुंश्च ब्राह्मणान् येत्र भोजयिष्यन्ति शक्तितः ते प्राप्स्यन्ति परं सौख्यम् इहामुत्र च मानवाः स्वामिनारायणाय स्वाहा ये गोमतीतडागे च स्नात्वा स्याम्पुरिमानवाः तप्तमुद्रा ग्रहीष्यन्ति तेषां नास्ति यमाद्भयं स्वामिनारायणाय स्वाहा येत्रागत्य करिष्यन्ति शक्त्या तीर्थविधिं जनः तेषां श्रीद्वारिकायात्रा सम्पूर्णेव भविष्यति स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा एवमुक्ता भगवता जनास्ते सकला अपि जातः प्रसन्नमनसस्तं प्रणेमुश्च भूपते स्वामिनारायणाय स्वाहा प्रातः स्नात्वात् गोमत्यां गृहीत्वा तप्तमुद्रिकः तद्दर्शनार्थमा जग्मुः प्रतिजग्मुश्च यूथशः स्वामिनारायणाय स्वाहा तेषां तु भक्तिं दृष्ट्वा तां भृशं तुष्टो भवधरिः उवासमासमेकं च तत्र भक्तजनैः सह स्वामिनारायणाय स्वाहा कृत्वा रामनवम्यां स कृष्णार्चन महोत्सवं भक्तानाज्ञापयत् सर्वान् गन्तुं देशं निजं निजं स्वामिनारायणाय स्वाहा देशान्तरागता भक्ता नन्दरामादयश्च ते स्वं स्वं देशं ततो जग्मुर्गायन्तस्तद्यशोमलं स्वामिनारायणाय स्वाहा स्वयं तु पारणं कृत्वा द्वादश्यां द्वारिकेश्वरं प्रणम्योपायो स्वामी पाश्चात्तिदुर्गपत्तनं स्वामिनारायणाय स्वाहा इत्थं श्रीद्वारिकाधीशो निजसद्भक्ततुष्टये वृत्तालयमुपेयाय धात्र्येकादशिकादिने स्वामिनारायणाय स्वाहा द्वारिकाया इव भूमि तद्दिनात् प्रथितं महत् वृत्तालयस्य माहात्म्यं नृपते मङ्गलप्रदं स्वामिनारायणाय स्वाहा चरित्रमेतत् परमस्य पुंसः पठिष्यति श्रोष्यति वापि यस्तु सौख्यं स लब्ध्वात्र यशस्ततोऽन्ते तद्धाम स प्राप्स्यति देववन्द्यम् स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे चतुर्थप्रकरणे वृत्तालयमाहात्म्ये तत्तीर्थकर्तव्यविधिनिरूपणनाम त्रयस्त्रिंशोऽध्यायः स्वामिनारायणाय स्वाहा अथ चतुर्थप्रकरणे चतुस्त्रिंशोऽध्यायः राजोवाच स्वामिनारायणाय स्वाहा मुक्तानन्दो भगवता प्रेषितो वट्टपत्तनं स मुने वादिनो जित्वा वृत्तालयमुपागतः स्वामिनारायणाय स्वाहा इति श्रुतं मया त्वत्तः कथं तेन जितास्तु ते गुरो एतन्निगदितुं सर्वज्ञो हि त्वमर्हसि स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा आसीद्वट्टपुरे राजन् रामचन्द्राभिदो द्विजः
तद्भ्राता च हरिश्चंद्र उभावे तो महामती स्वामिनारायणाय स्वाहा बहुश्रुतौ विशेषेण वेद्यशास्त्रविशारदौ राजमान्यौ धर्मनिष्ठौ आस्तिकौ च विवेकिनौ स्वामिनारायणाय स्वाहा शोभारामाभितश्चान्यो द्विजस्तत्राभवच्छुचिः वेदशास्त्रार्थ निपुणः आस्तिको राजमानितः स्वामिनारायणाय स्वाहा नारूपन्ताभिधश्चान्यो राजा मात्यो बहुश्रुतः तथा चिन्मयारावाख्यः क्षत्रवीरश्च तादृशः स्वामिनारायणाय स्वाहा मुमुक्षवो हि पञ्चेते स्निग्धाश्चासन परस्परं बहुशास्त्रसुतेर्नापुः स्वोपास्ये के निश्चयं स्वामिनारायणाय स्वाहा तत्रस्थं दाक्षिणात्यं ते बहुशास्त्रविदं द्विजं नाम्ना हरिहराचार्यम् अपृच्छन्नेकदा नृप स्वामिनारायणाय स्वाहा आचार्यवर्य पृच्छामो वयं त्वां बहुवित्तमं तत्श्रुत्वेव यथा तत्त्वम् उत्तरं दातुमर्हसि स्वामिनारायणाय स्वाहा गोलोकेऽथ च वैकुण्ठे भगवान् ब्रह्मपत्तने अस्तीति श्रूयते लोके तथैव क्षीरसागरे स्वामिनारायणाय स्वाहा चतुर्भुजश्चाष्टभुजो द्विभुजश्चापि सोच्युतः श्रुतेस्तस्त्वमाख्याहि को वा ध्येयो मुमुक्षुभिः स्वामिनारायणाय स्वाहा रामं कृष्णं नृसिंहं च भक्तः केचिदुपासते अतस्त्वं भगवद्भक्तो ब्रूहि नः स्वविनिष्ठितं स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इति पृष्टः सतेर्विप्रो भूरिदम्भविचक्षणः राजकीय हि सेव्यमानस् तर्कबुद्धिरुवाच तान् स्वामिनारायणाय स्वाहा द्विजाः शृणुत मद्वाक्यं यूयं हि स्थमुमुक्षवः अतो हितं हि युष्माकं कथयामि सुनिश्चितं स्वामिनारायणाय स्वाहा य ईश्वरोऽस्ति भगवान् गोलोकादिषु धामसु शास्त्रेषु उक्तः स तु कलौ साक्षात् प्राप्यो न कस्यचित् स्वामिनारायणाय स्वाहा तस्मात् तस्यैव सततं नाम संकीर्तनं द्विजाः यूयं कुरुत तेनैव भुक्तिं मुक्तिं च यास्यथ स्वामिनारायणाय स्वाहा कृत्य यध्यायतो विष्णुं त्रेतायां यजतो मखे द्वापरे परिचर्यायां कलो तद्हरिकीर्तनात् स्वामिनारायणाय स्वाहा इति भागवतोक्तेश्च भक्तिर्नान्या कलौ ततः तपोयोगश्च नियमाः कलौ साध्या न वै नृभिः स्वामिनारायणाय स्वाहा त्रियुगत्वात् तथा विष्णोर्नावत्रारोत्र तस्य च अतो परोक्षानुभवः कथा मात्रं न वस्तुतः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा एवमुक्ता द्विजास्तेन ते तद्वाक्यप्रतीतयः कलौ केवलनाम्नैव निष्टिक्युः श्रेय आत्मनः स्वामिनारायणाय स्वाहा ततो विवादं चक्रुस्ते तत्र च शास्त्रिभिः स्वमतं स्थापयन्ति स्म सभासु बहुयुक्तिभिः स्वामिनारायणाय स्वाहा विदुषो युक्तिनिपुणान् राजमान्यांश्च तान् नृप जेतुं शशाक न क्वापि सभायां कोऽपि पूरुषः स्वामिनारायणाय स्वाहा भक्तानां तु हरेः प्राय उपहासं त आचरन् प्रत्यक्ष भगवत् प्राप्त्या श्रेयः स्यादिति वादिनां स्वामिनारायणाय स्वाहा अथ तेनादजिद्भक्त गृहे शुश्रुवुरागतं मुक्तानन्दं हरेर्भक्त मुख्यं प्राक्षुत सद्गुणं स्वामिनारायणाय स्वाहा ततः संहत्य पश्चापि तद्दर्शनमिषेण ते आजग्मुस्तस्य निकटं स्थितस्य जनसंसदि स्वामिनारायणाय स्वाहा मानितास्तेन मुनिना तं प्रणम्य च तत्पुरः निषेधुः प्रहसद्वक्त्र विनीता इव साधवः स्वामिनारायणाय स्वाहा पौराणिकः शास्त्रिणश्च बहवो वैष्णवास्तथा तत्र जग्मुः शाम्भवाश्च प्रेक्षकाश्चेतरे जनाः स्वामिनारायणाय स्वाहा ततः सभायां जनसङ्कुलायां तान् प्रष्टुमुत्कान् स्फुरदोष्ठयुग्मान् स्मरन् स्वचित्ते हरिमेव मुक्ता नन्दो जगाद क्षितिपालपूर्वं स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गी जीवने नारायणचरित्र धर्मशास्त्र चतुर्थ प्रकरणे त्रियुगशब्दार्थनिर्णये वादिप्रतिवादिसमागमनिरूपण नाम चतुस्त्रिंशोऽध्यायः स्वामिनारायणाय स्वाहा अथ चतुर्थ प्रकरणे
पञ्चत्रिंशोऽध्यायः मुक्तानन्द उवाच स्वामिनारायणाय स्वाहा प्रष्टव्यं यदि किंश्चित् स्याद् युष्माकं हृदये द्विजः तर्हि पृच्छत्य मामद्य यूयं शास्त्रानुसारतः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इत्युक्ता मुनिना ते तु जिज्ञासुजनवन्नृप गूढाशयस्तं पप्रच्छुः सर्वेषां शृण्वतां नृणां स्वामिनारायणाय स्वाहा वादिन ऊचुः स्वामिनारायणाय स्वाहा श्रेय आत्यन्तिकं नृणाम् इह केन भवेन्मुने तत्साधनं यथा शास्त्रं निश्चितं ब्रूहि नोऽधुना स्वामिनारायणाय स्वाहा इति पृष्टः स तैः प्रश्नं सर्वसंशयनाशनः तदाशय बुभुत्सुस्तान् प्रोवाच मुनिसत्तमः स्वामिनारायणाय स्वाहा मुक्तानन्द उवाच स्वामिनारायणाय स्वाहा एतावत्कालपर्यन्तं भवद्भिः किं नु निश्चितं स्वश्रेयः साधनं तन्मे यूयं वदत सुव्रतः स्वामिनारायणाय स्वाहा वादिन ऊचुः स्वामिनारायणाय स्वाहा नाम संकीर्तनं विष्णोः कलिकल्मषनाशनं निःश्रेयसकरं नूनम् इत्यस्माभिर्विनिष्ठितं स्वामिनारायणाय स्वाहा मुक्तानन्द उवाच स्वामिनारायणाय स्वाहा हृदये भगवन्मूर्तिं यथा द्रष्टां विभावयन् यः कीर्तयति नामानि स नाम फलमाप्नुयात् स्वामिनारायणाय स्वाहा मनो यस्य तु विभ्रान्तं धावत्येव समन्ततः सांसारिकपदार्थेषु तस्य किं हरिनामभिः स्वामिनारायणाय स्वाहा नारायणस्य ध्येयस्य विना प्रत्यक्षदर्शनं नाम कीर्तनवेलायां कुतः स्यात् तस्य दर्शनं स्वामिनारायणाय स्वाहा दृष्टान् ग्राम्यान् पदार्थांश्च हृदये ध्यायतो निशं नाम कीर्तनमात्रेण मोक्षो भवति दुर्लभः स्वामिनारायणाय स्वाहा नाममात्रेण मोक्षश्चेत् त्रिकाण्डविषयास्तदा व्यर्था भवेर्युर्निगमाः साधनानि च सर्वशः स्वामिनारायणाय स्वाहा तथा सति तु युष्माकं वेदबाह्यं मतं भवेत् मोक्षे परोक्षानुभवो हेतुर्नो नेगमो मतः स्वामिनारायणाय स्वाहा कीर्तनेन हरेर्नाम्नां स्यात् पुण्यं चागसंशयः सद्यः संसृतिमोक्षस्तु स्यात् तत्प्रत्यक्षदर्शनात् स्वामिनारायणाय स्वाहा तस्माद् भवद्भिर्दृष्टोऽस्ति साक्षान्नारायणो न वा दृष्टश्चेत् सिद्धिमाप्तः स्तः न चेत् तत्कुरुतोद्यमं स्वामिनारायणाय स्वाहा वादिन ऊचुः स्वामिनारायणाय स्वाहा धर्मभक्त्यवबोधाख्यं वैदिकं साधनं तु यत्क्षणभङ्गुर्देहेस्तद् दुष्करं हि कलो नृभिः स्वामिनारायणाय स्वाहा नाममात्रेण कल्याणम् अस्माभिस्तन्मतं हरेः घोरे कलियुगे तस्य कुतः प्रत्यक्षदर्शनं स्वामिनारायणाय स्वाहा अजामिलो महापापी नामोच्चारणमात्रतः नारायणस्य सम्प्राप मुक्तिं त्वमपि वेत्सि तत् स्वामिनारायणाय स्वाहा मुक्तानन्द उवाच स्वामिनारायणाय स्वाहा नाममात्रेण या मुक्तिः सा तु ज्ञेयाघसञ्चयात् यमपाशाच्च वेत्युक्तं श्रीमद्भागवते द्विजाः स्वामिनारायणाय स्वाहा नामोच्चारणमाहात्म्यं हरेः पश्यत पुत्रकाः अजामीलोऽपि यन्नेव मृत्युपाशादमुच्यत स्वामिनारायणाय स्वाहा तस्मात् संकीर्तनं विष्णोर्जगन्मङ्गलमंहसां महतामपि कौरव्य विध्येकान्तिकनिष्कृतं स्वामिनारायणाय स्वाहा अजामीलो नाममात्रान् मुक्तिं प्रापेति चेन्मतं गङ्गाद्वारे कुतस्तर्हि स योगाभ्यास समाचरत् स्वामिनारायणाय स्वाहा अतः स तु हरेर्नाम्ना मुक्तो घेभ्यस्तथा यमात् मुक्तिं तु विष्णुभृत्यानां दृष्ट्या प्रापेति वच्म्यहं स्वामिनारायणाय स्वाहा कलौ युगेन प्रत्यक्षो हरिः स्यादिति यद्वचः सत्पुंसां तन्न केनापि कथ्यते वेदवेदिना स्वामिनारायणाय स्वाहा नारायणावतारोऽत्र हरिरस्ति गुरुर्हिनः सहस्रशो जनैस्तस्य मया चैश्वर्यमीक्षितं स्वामिनारायणाय स्वाहा सहजानन्दनाम्ना स प्रसिद्धो वर्ततेऽधुना असदेवं मतं तस्माद् भवद्भिर्यदुरिदितं स्वामिनारायणाय स्वाहा प्रमाणेभ्यो हि सर्वेभ्यः प्रत्यक्षं बलवत्तरम्
अनुमानादिभिस्तस्य बाधः कर्तुं न शक्यते स्वामिनारायणाय स्वाहा शृणुतान्यच्च वक्ष्यामि रहस्यं शास्त्रसम्मतं हेतुर्हर्यवतारस्य ज्ञेयः सत्शास्त्रतो बुधैः स्वामिनारायणाय स्वाहा धर्मग्लानिर्यदा भूमौ जायते दुर्जनैः कृता तदावतारं गृह्णाति हरिः शास्त्रेष्वितीर्यते स्वामिनारायणाय स्वाहा दैत्या हिंसानुरक्ताश्च अवध्यः सुरसत्तमेः राक्षसाश्चापि लोकेऽस्मिन् यदुत्पद्यन्ति दारुणः स्वामिनारायणाय स्वाहा तदाहं सम्प्रसूयामि गृहेषु शुभकर्मणां प्रविष्टो मानुषं देहं सर्वं प्रशमयाम्यहं स्वामिनारायणाय स्वाहा इत्थं हि भारते प्राह मार्कण्डेयं जनार्दनः वदामि भगवद्गीता वाक्यं वोऽथ शुचिव्रतः स्वामिनारायणाय स्वाहा यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं स्वामिनारायणाय स्वाहा परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे स्वामिनारायणाय स्वाहा इति श्रीभगवद्गीता वाक्यं जानीत सुव्रताः प्रमाणानां प्रमाणं हि गीता भागवती मता स्वामिनारायणाय स्वाहा श्रीमद्भागवतं चापि प्रमाणं बलवत्तरं वेदशास्त्रपुराणानां सारभूतं यतोऽस्ति तत् स्वामिनारायणाय स्वाहा यदा ह्यधर्मेण तमोधियो नृपा जीवन्ति तत्रेष हि सत्त्वतः किल तत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि दधद् युगे युगे स्वामिनारायणाय स्वाहा यो न सपत्ने वृषमर्द्यमानन् देवर्षितिर्यङ्गनृषु नित्य एव कृतावतारस्तनुभिः स्वमायया कृतात्मसात्वाति युगे युगे च स्वामिनारायणाय स्वाहा इत्यादीनि च वाक्यानि श्रीमद्भागवताभिधे पुराणे शतशः सन्ति चिन्तनीयानि तान्यपि स्वामिनारायणाय स्वाहा अधर्मवृद्धिर्नास्येव कलो युष्मन् तेऽत्र किं धर्म एवास्ति किं पुष्टो नावतारो यतो हरेः स्वामिनारायणाय स्वाहा अन्यच्च भक्तः शृणुत मद्वाक्यं वोहितावहं येऽवतारः कलौ विष्णोर्नेत्यूचुस्तान् हि पृच्छत स्वामिनारायणाय स्वाहा भारतं पञ्चमो वेदस्तत्र भागवते तथा नरनारायणस्याति कथा कृष्णार्जुनाकृतेः स्वामिनारायणाय स्वाहा कलावेव तयोर्जन्म तथा बुद्धस्य कल्किनः यदुच्यते पुराणादौ तत्किं सत्यम् उतानृतं स्वामिनारायणाय स्वाहा धर्मप्रवर्तकाश्चान्ये आचार्यः कलिसम्भवः अवतारा हरेः शिष्टे कथ्यन्ते तच्च किं मृषा स्वामिनारायणाय स्वाहा अतः कलौ न मन्यन्ते येऽवतारं हरेर्जनाः तेषां शास्त्ररहस्यस्य ज्ञानं नास्तीति निश्चयः स्वामिनारायणाय स्वाहा पूर्वापरविरोधं च स्ववाक्येष्वपि ते जनः न विदुर्मन्दमतयो धनार्थं जनवञ्चकः स्वामिनारायणाय स्वाहा यं निषेधन्ति च कलौ तत्कथामेव कुर्वते तथापि तं न जानन्ति कृष्णो जातः कदेति ते स्वामिनारायणाय स्वाहा मार्गः संसारिणामन्यो ह्यन्य एव मुमुक्षुतां मुमुक्षुभिर्मुमुक्षूणाम् अध्वा सेव्यो न चापरः स्वामिनारायणाय स्वाहा ये ये मुमुक्षवो जातास्ते ते सत्सङ्गतो भुवि सम्प्राप्तः परां सिद्धिं भ्रष्टाश्चासन् कुसङ्गतः स्वामिनारायणाय स्वाहा हरिर्न स्याद्यदि कलो प्रत्यक्षो भूतले क्वचित् सन्तः कुतस्तदात्र स्युः श्रयणीया मुमुक्षुभिः स्वामिनारायणाय स्वाहा अपरोक्ष परब्रह्म साक्षात्कारो हि लक्षणं सतां मुख्यतया प्रोक्तं कुतः स्यात् तद्हरिं विना स्वामिनारायणाय स्वाहा यस्य यस्य पुरा मुक्तिर्जाता संसृतिबन्धनात् हरेर्हरिजनानां वा सङ्गेनेवोदितास्ति सा स्वामिनारायणाय स्वाहा कलौ तु नास्ति भगवान् स्तं विना च न तज्जनाः किमर्थं तर्हि मोक्षाशा कर्तव्यात्र मुमुक्षुभिः स्वामिनारायणाय स्वाहा शास्त्रेषु नरदेहो हि मोक्षसाधनमुच्यते
तं प्राप्यापि नयो मुक्तः स चात्मग्नोऽपि कथ्यते स्वामिनारायणाय स्वाहा नृदेहमाद्यं सुलभं सुदुर्लभं प्लवं सुकल्पं गुरुकर्णधारं मयानुकूलेन नभस्वतेरितं पुमान् भवाब्धिं न तरेत् स आत्मः स्वामिनारायणाय स्वाहा इत्यादिर्भिर्हि शतशो हरिवाक्ये नृदेहवाक् अमुक्तः संस्कृतेर्यो स्वात्महेत्युच्यते बुधेः स्वामिनारायणाय स्वाहा नरदेहं विना नैव देहे नान्येन कर्हिचित् ज्ञानं स्यात् स्वात्मपरयोर्मुक्तिर्ज्ञानादृते न च स्वामिनारायणाय स्वाहा दुर्लभो मानुषो देह इति सर्वैरुदीर्यते अनेक संभावन्ते च सोति पुण्यैर्वाप्यते स्वामिनारायणाय स्वाहा सोऽस्माकमद्य सम्प्राप्तस्तदा त्वस्ति कलिर्महान् अदर्शनं हरेरेव यत्र लोकैरुदीर्यते स्वामिनारायणाय स्वाहा यदा युगं हि सत्यादि भवेदत्र तदा तु नः पश्चादीरूपता स्याच्चेत् तर्हि कुर्यात् कृतादि किं स्वामिनारायणाय स्वाहा बहून्यतीतान्यस्माकं सत्यादीनि युगानि वै तत्रापि न हरिः क्वापि श्रित इत्येव वेद्म्यहं स्वामिनारायणाय स्वाहा हर्याश्रयो यदि कृतो भवेदस्माभिरेकदा मलमांसमये पिण्डे तर्हि स्यात् पतनं कुतः स्वामिनारायणाय स्वाहा तस्माद् यदा मनुष्यत्वम् अस्माकं स्यात् तदा भुवि हरेरप्यवतारोऽत्र भवेद् इत्यवधार्यतां स्वामिनारायणाय स्वाहा अन्यथा नात्महन्तृत्वं जीवस्योच्चेत सज्जनैः ततः कलावपि हरिर्भुवि स्यादित्यवे तत्वे स्वामिनारायणाय स्वाहा हरेः समागमो न स्यात् कलौ चेन्मुक्तिसाधनं युगान्तरे जनास्तर्हि जन्मेच्छन्ति कुतः कलौ स्वामिनारायणाय स्वाहा कृतादिषु प्रजा राजन् कला विच्छन्ति सम्भवम् कलो खलु भविष्यन्ति नारायण परायणः स्वामिनारायणाय स्वाहा इति योगेश्वरः प्राहुर्जनकं नृपतिं पुरा यदि नारायणो न स्यात् कुतः स्युस्तत्परा जनाः स्वामिनारायणाय स्वाहा तस्मान्नारायणो नूनं सर्वदेव भवेद् भुवि तं प्राप्य भक्तिः कर्तव्या भक्तेर्नवविधा ततः स्वामिनारायणाय स्वाहा इति प्रोक्तं मया भक्तः शास्त्रानुभवसम्मतम् अत्र चेत् संशयः कश्चित् पुनः प्रश्नो विधीयतां स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा सत्शास्त्रार्थैर्गुम्फितां तस्य वाचं श्रुत्वा ते वै वादिनस्तज्जयाशां नष्टप्रायां मेनिरेथेक्षकास्तां नष्टामेव क्षोणिपाले तरेतु स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरितधर्मशास्त्रचतुर्थप्रकरणे त्रियुगशब्दार्थनिर्णये कलियुगेऽपि भगवदवतारसत्त्वनिरूपणनाम वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमेर्मुदा धर्मनन्दनमहं विचिन्तये ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वासुदेवाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नरनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रभवे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्ति धर्मात्मजाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अजन्मने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री हरये नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री हरि कृष्णाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री घनश्यामाय नमः ओम श्री स्वामिनारायणाय
स्वामीनारायणाय ओम स्वाहा श्री धार्मिकाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा श्री भक्तिनंदनाय नमः। ओम श्री स्वामीनारायणाय ओम स्वाहा श्री बृहत्पतधराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री शुद्धाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री राधा कृष्णेष्ट देवताय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री मरुत्सुत प्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री काल भैरवाद्यति भीषणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री जितेन्द्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री जीताहाराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री तीव्र वैराग्याय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री आस्तिकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री योगेश्वराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री योग कला प्रवृत्ते नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अतिधैर्यवते नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री ज्ञानिने नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री परमंसाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री तीर्थकृते नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री तीर्थिकार्चिताय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री क्षमानिधे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सदोदिद्राय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री ध्याननिष्ठाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री तपः प्रियाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सिद्धेश्वराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम स्वतंत्राय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री ब्रह्म विद्या प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री पाषंडोच्छेदन पटवे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम स्वस्वरूपाचल स्थिते नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री प्रशांत मूर्तये नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री निर्दोषाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री असुर गुरुवादि मोहनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री तिकारुण्य नयनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री ऊर्ध्वार्ध प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री महाव्रताय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री साधुशीलाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री साधु विप्र प्रपूजकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अहिंसा यज्ञ प्रस्तोत्रे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री साकार ब्रह्मवर्णनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री स्वामीनारायणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री स्वामिने नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कालदोष निवारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम सत्शास्त्र व्यसनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम सद्य समाधि स्थितिकारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कृष्णार्चा स्थापन कराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कौलद्वीषे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कलिधारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री प्रकाश रूपाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री निर्दम्भाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सर्वजीव हितावहाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री भक्ति संपोषकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री वाग्मिने नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम चतुर्वगफलप्रदाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री निर्मत्सराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री बुद्धिदात्रे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अतिपावनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री बुद्धर्ते नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री ब्रह्मधाम दर्शकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अपराजिताय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री आसमुद्रांत सत्कीर्तये नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री संस्कृति मोचनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री उदाराय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सहजानंदाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री साध्विधोन प्रवर्तकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री कंदर्पदर्पदलनाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री वैष्णवक्रतुकारकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री पंचायतन सन्मानाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री नैष्ठिक व्रत पोषकाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री प्रगल्भाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम निस्पृहाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम सत्य प्रतिज्ञाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री भक्तवत्सलाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अरोषणाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री दीर्घदर्शिने नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री षडूर्मि विजय क्षमाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री निरहंकृतये नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अद्रोहाय नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री ऋजवे नमः। ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सर्वोपकारकाय नमः। ओम श्री स्वामीनारायणाय
स्वामीनारायणाय स्वाहा ओम श्री नियामकाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री उपशमस्थितये नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री विनयवते नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री गुरुवे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अजातवैरिणे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री निर्लोभाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री महापुरुषाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री आत्मदाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री अखंडितार्ष मर्यादाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री यमदूत विमोचकाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री पूर्णकामाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सत्यवादिने नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री गुणग्राहिणे नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री गतस्मयाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम सदाचार प्रियतराय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री सर्वमंगल सद्रूपनाना गुण विचेष्टिताय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री स्वामीनारायणाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री स्वामीनारायणाय नमः ओम श्री स्वामीनारायणाय स्वाहा ओम श्री स्वामीनारायणाय नमः ओम श्री स्वामीनारायणाय स्वाहा इति श्री जनमंगल नामावली समाप्ता स्वामीनारायण भगवाननी जय श्री हरि कृष्ण महाराजनी जय श्री राधारमण देवनी जय श्री लक्ष्मी नारायण देवनी जय श्री नर नारायण देवनी जय श्री गोपीनाथ जी महाराजनी जय श्री मदन मोहन जी महाराजनी जय श्री काष्ठभंजन देवनी जय जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी प्रभु वंदु कर जोड़ी चरणे शीश धराती चरणे शीश धराती दुख ना क्या तोड़ी प्रभु जय सद्गुरु स्वामी नारायण नर भ्राता द्विज कुल तनुधारी प्रभु द्विज कुल तनुधारी पामर पतित उधार्य पामर पतित उधार्य अगणित नर नारी प्रभु जय सद्गुरु स्वामी नित्य नित्य नौतम लीला करताय विनाशी प्रभु करताय विनाशी 68 तीरथ चरणे 68 तीरथ चरणे कोटि गया काशी प्रभु जय सद्गुरु स्वामी पुरुषोत्तम प्रगटनु जे दर्शन करशे प्रभु जे दर्शन करशे काल कर्म थी छोटी काल कर्म थी छोटी कुटुंब सहित तरशे प्रभु जय सद्गुरु स्वामी आय अवसर करुणा निधि करुणा बहु कीधी वाले करुणा बहु कीधी मुक्तानंद कहे मुक्ति मुक्तानंद कहे मुक्ति सुगम करी सिद्धि प्रभु जय सद्गुरु स्वामी जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु
बलवंत बहु नामी प्रभु जय सदगुरु स्वामी। बोलो स्वामीनारायण भगवाननी जय। अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए। सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए।